हस्तिनेमिसत्त्वस्तसिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्य पुरातनः शरीरभूतबुद्भोक्ता कपीन्द्रो भूरिदक्षिणः सोमपो मृतमः सोमः पुरुजित्पुरुषोत्तमः विनयो जय सत्यसन्धो दाशारः सात्वतां पतिः जीवो विनयता साक्षी मुकुन्दो मितविक्रमः अम्भोनिधिरनन्तात्मा महोदधिशयोऽन्तकः अजो महारस्वाभाव्यो हितामित्रप्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मा त्रिविक्रमः महर्षि कपिलाचार्य कृतज्ञो मेदिनीपतिः त्रिपदश्रीदशाध्यक्षो महाशङ्खकृतान्तकृत महावराहो गोविन्दः सुषेण।